श्रीकमलाकवचं श्रीगणेशाय नमः। ॐ अस्याश्चतुरक्षरा विष्णो वनितायाः कवचस्य श्रीभगवान् ऋषेः अनुष्टुप् छन्दः वाग्भवा देवता वाग्भवं बीजं लज्जा शक्तिः रमा कीलकं कामबीजात्मकं कवचं मम सुकवित्वपाण्डित्यसमृद्धि सिद्धये पाठे विनियोगः। अहंकारो मस्तके पातु वाग्भवं सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करे जिह्वायां मुखवृत्ते च कर्णयोर्दन्तयोर्नसे ओष्ठाधारे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णो वनिता लक्ष्मी श्रीवर्णरूपिणे कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वते हृदये मणिबन्धे च ग्रीवायां पार्श्वयोर्द्वयोः पृष्ठदेशे तथा गुह्ये वामे च दक्षिणे तथा उपस्थे च नितम्बे च नाभौ जङ्घाद्वये पुनः जानुचक्रे पदद्वन्द्वे घुटिके अङ्गुलिमूलके स्वधातु प्राणशक्त्यां वा सेमन्यां मस्तके तथा सर्वाङ्गे पातु कामेशे महादेवे समुन्नतिः पुष्टिः पातु महामाया उत्कृष्टे सर्वदावतो रिद्धि पातु सदा देवे सर्वत्र शम्भुवल्लभा वाग्भवा सर्वदा पातु पातु मां हरगेहिने रमा पातु महादेवे पातु माया स्वराट् स्वयं सर्वांगे पातु मां लक्ष्मीर्विष्णुमाया सुरेश्वरे विजया पातु भवने जया पातु सदा मम शिवदूते सदा पातु सुंदरे पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु त्वरिता पातु मां नित्यमुग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रिः सदावतु नवदुर्गा सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्रः पातु सदा मम मात्रः पातु सदा दिव्यश्चक्रस्था योगिनी गणा सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवी च लक्ष्मी सर्वसमृद्धिदा। इति विश्वसारतन्त्रे श्रीकमलाकवचं सम्पूर्णम्।